ఓం శ్రీ సాईश्वराय नमः हरिः ఓం ఓం तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे couple of pronunciation watchouts. The highlighted yellow words are anuswaras, and you don't pronounce an anuswara completely. For example, we don't say tacham yo ravruni mahe, but we say tachai yo ravruni mahe. The I sound comes after the anuswara because the anuswara is followed by a ya. Similarly, gatum yajnaya, gatum yajnapataye, ऊर्ध्वंजिगातु unga sound comes here. ऊर्ध्वंजिगातु भेषजम शन्नो अस्तु द्विपदे शन चतुष्पदे ओम शांति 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 ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्. Here the pronunciation watchouts are at Sahasraksha Sahasrapat, Visarga followed by a Sa. You will have a Sa at the end of the Sahasraksha. So it is not Sahasrakshaha, but Sahasraksha Sahasrapat. Similarly, Anuswara followed by a Va, a U sound comes here. Sabhomeo Vishvato Vritva. Atyatishthadashangulam. So there is a Mahaprana on that Tha. Atyatishthadashangulam. पुरुष एवेदगुं सर्वं यद्भूतं यच्छ भव्यं उतामृतत्वस्येषानः यदन्नेनातिरोहति पुरुष एवेदगुं सर्वं यद्भूतं यच्छ भव्यं उतामृतत् वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि. So here it is not Mritam Divi, it is Mritan Divi. Tripadasya Divi. Etavanasya Mahima Ato Jayagascha Purushaha Pado Osya Vishwabhutani Tripadasya Divi. एतावानस्य महिमा अतो ज्यायागश्च पूरुषः
पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि विश्वं व्यक्रामत becomes Vishwam Vyakramat and Sashananashane Abhi. There is a slight pause after the ne because the next letter is starting with a vowel. So short vowel followed by short vowel, there is a pause, virama. त्रिपादूर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि त्रिपादूर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः. So there is a virama after virajo, o and a. The virajo is ending with the vowel o, and the next letter adhi is starting with the a. So there is a slight virama. Similarly, sajato, o and a atyarichata, slight virama. तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः. वसन्तो, not vasanto, vasanto virama here. Asya sidajyam grishma virama again. Idhma sharadhavihi yat purushena havisha deva yajnamatanvata vasanto asya sidajyam grishma idhma sharadhavihi yat पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः. सप्तास्यासन् परिधयः त्रिसप्तः समिधः कृताः एवा यद्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुम्. सप्तास्यासन् परिधयः त्रिसप्तः समिधः कृताः एवा यद्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुम्. तै यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मा
सारी तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये. After sadhya, there is a virama because the next is a rishayaschaye. Sadhya rishayaschaye. तस्माद्यज्ञा सर्वहुतः संभृतं पृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यां ग्राम्याश्च ये तस्माद्यज्ञा सर्वहुतः संभृतं पृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञा सर्वहुतः ऋचः सामानि जिग्निरे छन्दागुंसि जिग्निरे तस्मात् यजुस्तस्मादजायत तस्माद्यज्ञा सर्वहुतः ऋचः सामानि जिग्निरे छन्दागुंसि जिग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजिग्निरे तस्मात् तस्माज्जाता अजावयः तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजिग्निरे तस्मात् तस्माज्जाता अजावयः. There is a virama after tasmadashva. Similarly, there is a virama after tasmajjata ajavayah. There is a virama here, there is a virama here. Yat purusham vyadaduhu katiधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरोपादावुच्येते. So there is a visarga followed by a va. There is a u sound. Yat purusham vyadaduhu vyadaduhu katidha vyakalpayan mukham kimasya kau bahu. There is a n sound here. Nga sound. Mukham kimasya kau bahu kavurupadavujyete. Yat purusham vyadaduhu कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरोपादावुच्येते. यत्पुरुषं व्यदधुः sorry यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरोपादावुच्येते. ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत. ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत. ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत.
चंद्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत चंद्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् नाभ्या आसी, those two long vowels, so there's virama here. Shirshno Dhyau Samavartata. There is a S sound here. It is Dhyauhu. Samavartata becomes Dhyau Samavartata. Padbhyam Bhumir Disha Shrotrat. Tatha Lokagum Akalpayan. Nabhya Asidantariksham Shirshno Samavartata Padbhyam Bhumirdish Shrotraat Tatha Lokagum Akalpayan Nabhya Asidantariksham Shirshno Samavartata पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते. So here Shakrah Pravidwan, there is a if sound here. Pradishascha tasraha tamevam vidva namrita iha bhavati. So there is a U sound after the Anuswara here. There is a virama after vidva namrita iha bhavati. Before iha there is a virama. धाता पुरस्ताद्यमुदा जहारा शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते धाता पुरस्ताद्यमुदा जहारा शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते
यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरशाश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वा नमृत इह भवति नान्यः पन्था विद्यते यनाय वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वा नमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा श्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे
ओम शांति शांति शांति।